स्तोत्र नमो मार्दण्डनाथाय स्थाणवे परमात्मने भैरवाय सुभीमाय त्रिधान्ये च नमो नमः मृतोद्धारदक्षाय गर्वोद्धरणेतवे तेजसाङ्केतवे हेतवे जगतामपि हिरण्यगर्भरूपाय दिप्रणोदाय ते नमः ओङ्कारव्याहृतिस्थाय महावीराय ते नमः वीरेशाय क्षेत्रेशाय नमो नमः वेदार्थाय च वेदाय वेदगर्भाय शम्भवे विश्वामित्राय सूर्याय सुरये परमात्मने महाभैरवरूपाय भैरवानन्ददायिने द्विविध्वन्तध्वंसाय महामोहविनाशिने मायान्धकारनाशाय चक्षुस्तिमिरभञ्जिने मन्त्राय मन्त्ररूपाय मन्त्राक्षरविचारिणे मन्त्रवाच्याय देवाय महामन्त्रार्थदायिने यन्त्राय यन्त्ररूपाय यन्त्रस्थाय यमाय ते यन्त्रैर्नियन्त्रैर्नियमैर्यमिनां फलदाय च अज्ञानातिमिरध्वंसकारिणि क्लेशहारिणि महापातके च महाभयविनाशिने भयदाय सुशीलाय भयनकरवाय ते विभत्साय च रौद्राय पिताभयप्रदायिने तेजस्वितेजरूपाय चण्डाय ते नमः बीजाय बीजरूपाय बीजगर्भाय ते नमः क्रोधगर्भाय देवाय लोकगर्भाय ते नमः महागर्भाय वैतुभ्यं यं ज्ञानगर्भाय ते नमः